शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। अहं श्रीपति त्रिपाठी कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयस्य स्नातकोत्तर धर्मशास्त्र विभागस्य प्राचार्योऽध्यक्षश्च अधुना आचार्यकक्षायाः छात्राणां कृते अध्यापनार्थं समुपस्थितोऽस्मि। अद्यतनः विषयः वर्तते व्रतस्वरूपम्। वैदिक ग्रंथेषु व्रतशब्दस्य प्रयोगविषये बहुशः प्रतिपादितम्। स्मृतिपुराणेषु निबन्धग्रन्थेषु च व्रतस्वरूपविषये विस्तृतं विवरणं समुपलभ्यते। तत्र अग्रगण्यस्मृतिकारः मनुः मनुस्मृतेः द्वितीयाध्याये व्रतशब्दस्य उल्लेखं कृत्वा तत्स्वरूपमपि सूचयति। तत्र मनोः अभिमतं यथा मनुष्यकृतानि सर्वाणि कार्याणि संकल्पजानि एव तथैव सर्वेषां संकल्पितानां कर्मणां व्रतमेव मूलम्। मनुभाष्यकारः मेधातिथिः मनोः श्लोकमुद्धृत्य तस्य श्लोकस्य व्याख्यानावसरे मानसो अध्यवसायो व्रतमिति व्रतस्वरूपम् उपस्थापयति। कस्मिन्नपि कर्मणि प्रवृत्तिनिमित्तं कर्मणः स्वरूपज्ञानं प्रथमतः आवश्यकं भवति। ततश्च मनुष्यः कर्मणः अनुष्ठानार्थं निश्चितं आतनोति। सैव अनुष्ठानात्मिका बुद्धिः अध्यवसाय स्वरूपा इति तस्य व्याख्यानेन स्पष्टीभवति। तत्र उदाहरणं च स्नातक व्रतादिकम् इति तेन प्रतिपादितम्। श्रावराचार्यः जैमिनीसूत्रस्य व्याख्याने व्रतविषये किञ्चित् कथयति। यथा व्रतमिति च मानसं कर्म संकल्प इति। तत्रोदाहरणं मनुस्मृतेः पंचमाध्याये वर्तते। तत्र तस्य व्रतमिति प्रकृत्य प्रजापति व्रतान्येव निर्दिष्टानि सन्ति। नोद्यन्तमादित्यमीक्षत इति। यथा च ईक्षणं न भवति तथा मानसव्यापारः कर्तव्यः तस्य च पालनमपि। अतः प्रजापतिव्रतेषु नियमः कर्तव्यतया च उद्यते। तेन च
प्रजापतिव्रतेषु शास्त्राणामर्थवत्वेन पुरुषार्थो विधीयते। पुनः व्रतपालनसमये कलञ्जभक्षणादिकं निषिद्धमस्ति। एतद्भवति निवृत्ति कर्म। व्रतस्य फलप्राप्त्यर्थं व्रतनियमानां पालनं यथा स्यात्, प्रतिषेधादीनामपि पालनं तथैव अस्माभिः करणीयम्। नियमः सर्वदा फलेन सम्बध्यते। निरुक्तकारोऽपि व्रतस्य स्वरूपं विवृणोति। तस्य मतानुसारं व्रतशब्देन निर्दिष्टकर्म एव ज्ञायते। व्रते केचन नियमाः पालनीयाः स्युः, केषाञ्चन निवृत्तिकर्मणां वारणमपि तत्र स्यात्। व्रतपालनसमये एतत् सर्वं शरीरमावृत्य तिष्ठति इति आपस्तम्भेन प्रतिपादितम्। तत्रैव स्नातकव्रतविषयेऽपि कथितमस्ति। तत्रोदयमादित्यमस्तगतमपि दर्शनं न कुर्यात्। एतदेव स्नातकव्रतस्य व्रतम्। अत्र निषेधात्मकं कर्म व्रतशब्देन अभिधीयते। वसिष्ठधर्मसूत्रेऽपि स्नातकव्रतादीनां वर्णनं कर्म प्रतिशब्देन अभिधीयते। वसिष्ठधर्मसूत्रे स्नातकादिव्रतानां विस्तृतं वर्णनम् अस्माभिः अवलोक्यते। तत्रापि विधिनिषेधाः कथिताः सन्ति। व्रतस्य इदमेव स्वरूपं स्मृतिमुद्भूतं वर्तते। पुराणेष्वपि व्रतस्य स्वरूपं बहुधा वर्णितम् अवलोक्यते। तत्र अग्निपुराणे व्रतस्य सुस्पष्टलक्षणं कृतम्। तस्योक्तिर्यथा शास्त्रेषु कथिताः पालनीयाः नियमाः व्रतशब्देन अभिधीयन्ते। नियमानां पालनेन तच्च व्रतं तपोष्वं भवति। नियमशब्देन तत्र दमादीनां पालनमेव कथितम्। व्रतकर्ता विहितानां नियमानां पालनं निषेधानां च त्यागं करोति। तेन च क्लेशः संजायते। अतः व्रतस्य तपोरूपत्वे न काचित् हानिः। तत्रेन्द्रियाणां विषयवासनाभ्यः निवृत्तिरेव नियमस्यार्थः। अतः व्रतकर्ता व्रतपालनसमये विषयवासनाभ्यः निवृत्तो भवेदिति शास्त्राणां विनिश्चयः। निरग्निकाः व्रतोपवासे श्रेयः पदं प्राप्नुयुरिति अग्निपुराणे उक्तमस्ति। केषुचित् व्रतेषु भोजनस्य प्रतिबन्धकारोऽपि विद्यते। स एव प्रतिबन्धक उपवासनाम्ना शास्त्रेषु प्रतिपादितः। तस्य अनेके भेदाः सन्ति। व्रतकर्ता तस्मात् एकं पक्षं स्वीकुर्यात्। महाभारतस्य अनुशासनपर्वणि भीष्मोक्तं व्रतस्य स्वरूपं विवृतमस्ति। तत्र व्रतशब्दस्य तपोरूपमुपवासरूपं चेति रूपद्वयं प्रकटितम्। तस्य मतानुसारमपि श्रुतिस्मृत्युक्ताः नियमाः साधारणव्रतेषु व्रतविशेषेषु च पालनीयाः स्युः। नियमानां सम्यक् पालने फलप्राप्तिर्भवति इति तत्र सूचितम्। गरुडपुराणेऽपि व्रतस्य स्वरूपं विस्तृतरूपेण कथितं वर्तते।
अग्निपुराणोक्तं व्रतस्वरूपम् अत्रापि स्वीकृतमस्ति। यत्र यमनियमादीनां पालनं भवति त्रिशवनस्नानमधः शयान इन्द्रियनिग्रहणं च विहितमस्ति तदेव व्रतमिति गरुडपुराणस्याभिमतम्। भविष्यपुराणेपि व्रतस्वरूपविषयकं वर्णनम् अवलोक्यते। तत्र व्रते उपवासस्य मुख्यत्वं स्वीकृतं, यस्मात् व्रतकर्ता उपवासं कृत्वा सर्वेभ्यो पापेभ्यो मुक्तः भवति। स च उपवासः श्रेयः प्राप्तरूपं भवतु प्रायश्चित्तरूपं वा भवतु तत्र सर्वभोगविवर्जितः स्यादिति नियमः। व्रतपालनसमये हविष्यभोजन स्नान सत्यवचन आहारलाघव अग्निकार्य अधः शयनादयः नियमाः अपि पालनीयाः भवन्ति। अतोऽस्मात् व्रतस्य नियमरूपं प्रतीयते। अमरकोशस्य ब्रह्मसर्गे व्रतस्य लक्षणं प्रकाशितमस्ति। तत्र अमरसिंहः उपवासादीनि पुण्यकर्माण्येव व्रतशब्देन विनिर्दिशति। धर्मनिबन्धकारः लक्ष्मीधरभट्टः कृत्यकल्पतरुग्रन्थे व्रतपरिभाषायाम् उपवासस्य स्वरूपमपि प्रकटितवान्। तत्रापि व्रतस्य नियमरूप प्रतिषेधरूप चेति रूपद्वयं भविष्यपुराणवचनोपस्थापनपूर्वकं प्रतिपादितम्। कृत्यरत्नाकरकारः चण्डेश्वरोऽपि भविष्यपुराणस्य उपवासरूपमुपस्थापयन् स्वाभिप्रायं विवृणोति। तत्र अहिंसा सत्यमस्तेयादिभिः गुणैः सह नियमेन अवस्थानमेव उपवासशब्देन ज्ञायते। व्रते पालनीयाः नियमाः अपि व्रतकर्त्रा स्वीकर्तव्याः। चण्डेश्वरः देवलोक्त व्रतविशेषम् अनेकमतमुपस्थापयति। तत्र शरीरतपनेन एव मनुष्यः पापमुक्तो भवति इति देवलस्याभिप्रायः। नारायणोपाध्यायः स्वग्रन्थे व्रतलक्षणमेनं करोति यथा दीर्घकालानुपालनीयाः संकल्पो व्रतमिति। यत्र निर्दिष्टकालं व्याप्य संकल्पपूर्वकं केचन नियमाः पाल्यन्ते तत्रैव व्रतशब्दः प्रयुज्यते इति तेषां स्वारस्यम्। स्वकर्तव्यविषये नियतसंकल्पो व्रतमिति श्रीदत्त हरिनाथ वर्धमान प्रभृतयः धर्मशास्त्रकाराः प्रतिपादयन्ति। मया इदं कर्म कर्तव्यमेव निषेधे च अकर्तव्यमिति ज्ञानविशेषः। अतएव संकल्पकर्म मनसा सिद्धेत्। सर्वे शास्त्रोक्त विषयाः संकल्पादेव जायन्ते इति मनुश्लोक व्याख्यानावसरे कुल्लूकभट्टोऽपि प्रतिपादयति। तत्र व्रतविषये रघुनन्दनोऽपि स्वाभिमतं प्रकटयन् एकादशी तत्त्वे व्रतं शास्त्रविहितो नियम इति वैयाकरणानां मतमुद्भाव्य अस्यार्थं प्रतिपादयति। अभिधानिकानां व्रतलक्षणं पूर्वोक्तानां स्मृतिकाराणां तत्र रघुनन्दनः समन्वयं विदधाति। समयप्रदीपकारः श्रीदत्तः स्वग्रन्थे व्रतस्य लक्षणमेवं करोति यथा स्वकर्तव्यविषयो नियतसंकल्पो व्रतम्। व्रतमुपवासादेः तेषामुपवासादीनानुष्ठाननैव व्रतसिद्धिः भवति। संकल्पो व्रतं पाल्यः संकल्पो व्रतं शास्त्रीय संकल्पो व्रतं व्रतत्वेन परिगणितं व्रतमिति पूर्वपक्षचतुष्टयं
उद्घाटयन् अत्र न दोषाविष्करणम् इति श्रीदत्तः। तस्य मतानुसारं नियतसंकल्पः द्विविधः भावविषयः अभावविषयश्च। इदं मया कर्तव्यमिति भावविषयः, इदं मया न कर्तव्यमिति अभावविषयश्च। भावविषये नियमानां पालनम्, अभावविषये च प्रतिषिद्धस्य कर्मणः निवृत्तिः इति ज्ञायते। एवमेव धर्मनिबन्धग्रन्थेषु व्रतस्य स्वरूपं मनोरमशैल्या बहुधा प्रतिपादितं दृश्यते। अनेन प्रकारेण प्रायशः सर्वैः धर्मशास्त्रकारैः व्रतस्वरूपं प्रतिपादितं। तेषु साररूपेण अनेके विचाराः मया अधुना प्रस्तुताः। बहुशः धन्यवादाः।